त्रिभुवन शिवाभ्यां त्रिगुणनुभवाभ्याम् आनन्दस्फुरदनुभवाभ्याम् अतिरियम् गलन्ती शम्भो तच्चरितचरितः गिरिविसर्जो गलन्ती दिकुल्यासरणिषु वदन्ती देवताम् दिशन्ती संसारभ्रमणपरितापोपशमनम् वसन्ती मच्चेदो हृदभविस्वानन्दनगरी त्रैवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटावारोदारं चलद्वर्गहारं वर्गधरं महादेवं देवं मयि सदेभावं पशुपतिं चिदानन्दं शाम्पं शिवम् अतिविडम्बं कृतिवजे सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदाः न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीनामपि विगडवाजां मधुरं चिरं याचे शम्भो शिवतरबलाम्बोज